नमामि दूतं रामस्य सुखदं च सुरद्रमम्। पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणम्। नानारत्नसमायुक्तकुण्डलादिविराजितम्। सर्वदाभीष्टदातारं सतां वै दृढमावहे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैः स्वशक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम्।